इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम् प्रवाचिका निधि तिवारी। प्रियेभ्यः श्रोतृजनेभ्यः स्वातन्त्र्य दिवसस्य हार्दाः शुभकामनाः। अथ वार्ताः। अद्य राष्ट्रम् 78तमं स्वतन्त्रता दिवसम् आमानयति। प्रधानमन्त्री नरेन्द्र मोदी शुभावसरेऽस्मिन् दिल्ल्याः रक्तदुर्गस्थलात् देशस्य समग्रस्य नेतृत्वं विधास्यति, अपि च राष्ट्रं सम्बोधयिष्यति। अस्य वर्षस्य स्वतन्त्रता दिवसस्य विषयो वर्तते विकसित भारतम् @74अधिक2000 इति। अत्रावसरे रक्षामन्त्रालयेन विज्ञापितं यत् समारोहोऽयं देशं विकसितं राष्ट्रं निर्मातुं नवीने दिशि प्रशासनस्य प्रयासान् सुदृढीकर्तुं मञ्चत्वेन कार्यं करिष्यति। रक्षाक्षेत्रमपि आत्मनिर्भरं कर्तुं अनेकानि संशोधनानि विहितानि। अवधेयास्पदं वर्तते यत् रक्तदुर्गे आयोक्ष्यमाणे समारोहे एतस्मिन् भूयोऽपि 6000 विशिष्टातिथयः आमन्त्रिताः सन्ति। तथा च प्रधानमन्त्री किसान सम्मान निधि योजनायाः आहत्य 250 लाभान्वितान् कृषकान् अतिरिच्य प्रधानमन्त्री फसल बीमा योजनायाः 250 लाभान्विताः कृषकाः एतस्मिन् समारोहे सोत्साहं भागं भजिष्यन्ति। साम्प्रतिके समये सम्पन्नायां पैरिसोलम्पिक क्रीडायां भागं स्वीकृतं भारतीय दलमपि आमन्त्रितम् अस्ति। विभिन्नेभ्यः राज्येभ्यः केन्द्रशासित प्रदेशेभ्यश्च 2000 यावत् जनाः आमन्त्रिताः सन्ति। राष्ट्रपति पदासीना द्रौपदी मुर्मुः प्रोक्तवती यत् भारतदेशः ऐक्यभावनया सह अग्रे वर्धति। स्वतन्त्रता दिवसस्य पूर्वसन्ध्यायां ह्यः स्वीये राष्ट्रसम्बोधने राष्ट्रपतिना निगदितं यत् समावेशस्य भावः देशस्य सामाजिक जीवनस्य प्रत्येकस्मिन् पक्षे व्यावृतो वर्तते। अनया सबलं प्रख्यापितं यत् सामाजिक न्यायं प्रशासनस्य सर्वोच्च प्राथमिकता वर्तते। राष्ट्रपतिः भारतीय संविधान निर्मातुः डॉ बी.आर. अम्बेडकरस्य उद्धरणं दत्त्वा उक्तवती यत् लोकतन्त्र तावदेव स्थिरं न भवितुं शक्यते यावत् सामाजिक लोकतन्त्रम् एतस्य मूले न भवति। राष्ट्रपतिः मुर्मुः अग्रे कथितवती यत् भारतं वर्धमानासु प्रमुखार्थव्यवस्थासु अन्यतमं विद्यते। अयं च गौरववहो विषयो वर्तते यत् भारतदेशं विश्वस्य 5मी बृहत्तमा अर्थव्यवस्थापि जाता। शीघ्रमेव 30 बृहत्तमासु अर्थव्यवस्थासु समाविष्टं भविष्यति। अस्य पदक्षेपस्य सर्वं श्रेयं कृषक श्रमिक योजनाकर्तृ उद्योगपतिभ्यः राष्ट्रपतिना प्रदत्तम्। रक्षामन्त्री राजनाथ सिंहः अवोचत् यत् प्रशासनेन देशस्य रक्षाक्षेत्राय अनेकानि संशोधनकार्याणि विहितानि। स्वातन्त्र्य दिवसस्य पूर्वसन्ध्यायाम् आकाशवाण्यां सशस्त्र सैन्यबलं सम्बोधयन् श्रीसिंहः इमां वार्तां कथितवान्। असौ अग्रे निगदितवान् यत् विगतेषु 10 वर्षेषु प्रायशः 6 लक्षकोटिरूप्यकाणां रक्षोपकरणानि स्वदेशे स्थापितेभ्यः उद्यमेभ्यः क्रीतानि। देशस्य च रक्षा उत्पादः द्विगुणमपि जातम्। स्वातन्त्र्यदिनस्य अवसरे आरक्षकस्य अग्निशामकस्य गृहरक्षकस्य नागरिकरक्षायाः संशोधनसेवायाः च 37,100 कर्मचारिणः वीरतासेवापदकैः च पुरस्कृताः जाताः। गृहमन्त्रालयः अवदत् यत् 13,200 कर्मचारिणः वीरतापुरस्कारेण पुरस्कृताः सन्ति इति वार्ताः।